मध्यमचरित्रम् मध्यमचरित्रस्य विष्णुर्ऋषिः महालक्ष्मीर्देवता उष्णिच्छन्दः शाकम्भरीशक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं श्रीमहालक्ष्मी प्रीत्यर्थं मध्यमचरित्रजपे विनियोगः अथ मध्यमचरित्रम् मध्यमचरित्रस्य वैष्णो महालक्ष्मीर्देवता महालक्ष्मिर्देवता शाकम्बरीशक्तिः दुर्गाबीजं वायुस्तत्त्वं यजुर्वेदस्वरूपम् श्रीमहालक्ष्मीप्रीत्यर्थं मध्यमचरित्रजपे विनियोगः श्रीमहालक्ष्मी ध्यानम् गदेषु कुलिशम् पद्मम् धनुः कुण्डिकाम् दण्डम् शक्तिमसिञ्च चर्म जलजम् घण्टांसुराभाजनम् शूलम् पाशसुदर्शने च ददतीम् हस्तैः प्रवारप्रभाम् सेवेशैरिभमर्दिनीमिहालक्ष्मीं सरोरस्थिताम् द्वितीयोऽध्यायः महिषासुरसैन्यवदः ॐ ह्रीं ऋषिरुवाच देवासुरमभूद्युद्धं पूर्णमब्दशतं पुरा महिषे सुराणामधिपे देवानां च पुरन्दरे द्वितीयोऽध्यायः महिषासुरसैन्यवदः ॐ ह्रीं ऋषिरुवाच देवासुरमभूद्युद्धम् पूर्णमब्धशतं पुरा महिषे सुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यम् पराजितम् जित्वा च सकलान् देवानिन्द्रो भून्महिषासुरः तत्रासुरैर्महावीर्यैर् देवसैन्यं पराजितं जित्वा च सकलान्देवानिन्द्रो भून्महिषासुरः ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेश गरुडध्वजौ ततः पराजिता देवाः पद्मयोनिं प्रजापतिम् पुरस्कृत्यागतास्तत्र यत्रेशगरुडध्वजौ यथा वृत्तन्तयोस्तद्वन्महिषासुरचेष्टितं त्रिदशः कथयामासुर्देवाभिभवविस्तरं यथा वृत्तन्तयोस्तद्वन्महिषा सुरचेष्टितम् त्रिदशाः कथयामासुर्देवाभिभवविस्तरम् सूर्येन्द्राज्ञनिलेन्दूनाय यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति सूर्येन्द्राज्ञनिलेन्दूनाय यमस्य वरुणस्य च अन्येषांचाधिकारांस स्वयमेवाधितिष्ठति स्वर्गान् निराकृता सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना स्वर्गा सर्वे तेन देवगणा भुवि विचरन्ति मर्त्या महिषेण दुरात्मना एतद्वः कथितम् सर्वमम रारिविचेष्टितम् च प्रपन्नास्मो वधस्तस्य विचिन्त्यताम् एतद्वकथितं कथितम् शरणं च प्रपन्नास्मो वधस्तस्य विचिन्त्यताम् इत्थन्निशम्यूनः निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटीकुटिलाननौ ततोतिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राममहत्तेजो ब्रह्मणः शङ्करस्य च ततोतिकोपपूर्णस्य चक्रिणो वदना ततः निश्चक्राममहत्तेजो ब्रह्मणः शङ्करस्य च